Kala Bhairavastakam is very, very nice to listen as well as to sing. It contains just nine stanzas. देवराजसेव्यमानपावनाग्रिपङ्कजं व्यालयज्ञसूत्रमिन्दुशेखरं कृपाकरं नारदादियोगिवृन्दवन्दितं दिगम्बरं काशिकापुराधिनादकालभैरवं भजे भानुकोटिभास्वरं भवाब्दितारकं परं नीलकण्ठमीप्सितार्धदायकं त्रिलोचनं कालकालमम्बुजाक्षमक्षशूलमक्षरं काशिकापुराधिनादकालभैरवं भजे शूलटङ्कपाशदण्डपाणिमाधिकारणं श्यामकायमाधिदेवमक्षरं निरामयं भीमविक्रमं प्रभुं विचित्रताण्डवप्रियं काशिकापुराधिनादकालभैरवं भजे भुक्तिमुक्तिदायकं स भुक्तिमुक्तिदायकं विशस्तचारु भक्तवत्सलं स्थितं समस्तलोकविग्रहं विनिक्मनन्मनोग्नहेमकिङ्किनीलसत्कटिं काशिकापुराधिनाद कालभैरवं भजे धर्मसेतुपालकं त्वधर्ममार्गनाशकं कर्मपाशमोचकं सुशर्मदायकं विभुं स्वर्णवर्णशेषपाशोभिताङ्गमण्डलं काशिकापुराधिनादकालभैरवं भजे रत्नपादुका प्रभाभिरामपादयुग्मकं नित्यमद्वितीयमिष्ठदैवतं निरञ्जनम् मृत्युदर्पनाशनं करालदंष्टमोक्षणं काशिकापुराधिनादकालभैरवं भजे अट्टः नष्टपात दृष्टिपात नष्टपापजालमुग्रशासनम् अष्टसिद्धिदायकं कपालमालिकाधरं काशिकापुराधिनादकालभैरवं भजे भूतसङ्घनायकं विश भूतसङ्घनायकं विशालकीर्तिदायकं भूतसङ्घनायकं विशालकीर्तिदायकं काशीवासलोकपुण्यपापशोधकं विभुम् नीतिमार्गकोविदं पुरातनं जगत्पतिं काशिकापुराधिनादकालभैरवं भजे कालभैरवाष्टकं पठन्ति ये मनोहरं ज्ञानमुक्तिसाधनं विचित् पुण्यवर्तनं शोकमोहदैन्यलोभकोपतापनाशनं प्रयान्ति कालभैरवाङ्ग्रि सन्निधिं न राध्रुवं प्रयान्तिकालभैरवाङ्ग्रि सन्निधिं न राध्रुवं प्रयान्तिकालभैरवाङ्घ्रि सन्निधिं न राध्रुवं ऐ थिङ्क् ऐ कमिटेड् मिस्टेक्स् It's very very nice to learn and sing. It's very very nice. Thanks.